अथ शक्तिभेदाः निरूप्यन्ते। सा च शक्तिः त्रिधा: रूढि, योगः, योगरूढिश्चेति। तत्र शास्त्रकल्पित अवयवार्थ अभाने समुदायार्थनिरूपित शक्ति रूढिः। शास्त्रकल्पित अवयवार्थ भान अभावे समुदायार्थनिरूपित शक्ति रूढिः इति। तत्र शब्दानां विषये प्रकृतिप्रत्यादीनाम् अर्थः विद्यते इति। तादृशार्थः शास्त्रकारकल्पितः इति च पूर्वमेव प्रतिपादितं। प्रकृतिप्रत्ययानाम् अर्थः वर्तते, तादृशार्थः शास्त्रकारकल्पितः। एवं च शास्त्रकारैः अवयवेषु अर्थाः कल्पिताः वर्तन्ते। तादृशार्थानाम् अभाने, तादृशार्थानां भान अभावे, तादृशार्थानां प्रकाशाभावे, तादृशार्थानाम् अस्वीकारे इति यावत् शास्त्रकारकल्पितानाम् अवयवार्थानां भानाभावे सति समुदायात् यस्य कस्यापि अर्थस्य प्रतीतिः भवति, प्रतिपत्तिः भवति। समुदायनिष्ठशक्त्या समुदायार्थनिरूपितशक्ति, समुदायार्थनिरूपित काचन शक्ति, तस्य रूढिः इति नाम। रूढिशक्तिः, तत्र रूढिशक्तिः, रूढि इति न पदं, रूढिः शक्तिः। शक्तिरूढिः, शक्तिः रूढिः इति पदच्छेदः। तत्र शक्तिरूढि इति स्थिते रोरि इति रेफलोपे ढलोपे पूर्वस्य दीर्घणः इति इकारस्य दीर्घे च शक्तिरूढिः इति रूपं। शक्तिः इत्येव पदं। तथा च अवयवानाम् अर्थाः वर्तन्ते, तेषाम् अवयवार्थानां बोधाभावे समुदायात् अर्थस्य बोधः भवति, कश्चन विशिष्टस्य अर्थस्य बोधः भवति, स एव रूढिः इत्युच्यते। यथा मणिनूपुरादौ। मणिः मणरणादिधातवः भ्वादिगणे शब्दार्थे पठिताः। मणरण इत्यादयः धातवः भ्वादिगणे शब्दार्थे पठिताः। तस्मात् औणादिके इन् प्रत्यये मणिः इति रूपं। मणुधातोः औणादिके इन् प्रत्यये मणि इति रूपं। तथा च शब्दकर्तृत्वं तस्य अर्थः, अवयवार्थः। परन्तु मणिशब्दस्य रत्नमित्येव अर्थः। तथा च अवयवार्थप्रतीत्यभावे, अवयवार्थस्य भानाभावे समुदायस्य कश्चन अर्थः उच्यते, रत्नम् इति। तद्वत् नूपुरः, नून्यस्तुतौ इति धातुः। स्तुत्यर्थकः नून्यधातुः। नोणः इति णकारस्य नकारादेशः। तस्मात् क्युप् प्रत्यये सम्पदादिभ्यः क्युप् इति सूत्रेण क्युप् प्रत्यये, क्युप् प्रत्ययस्य सर्वस्यापि लोपे सुबि ऋत्वे विसर्गे नूः इति रूपं, नूः इति रूपं। तथा च तस्य स्तुत्यर्थकत्वं, नून्यस्तुतौ इति धातुः, स्तुत्यर्थकत्वं नू इत्यस्य वर्तते। पुनः पुरः, पुरधातोः अग्रगमनम् अर्थः। तस्मात् इगुपथज्ञाप्रेकिरः कः इति कप्रत्यये पुरः इति रूपं। पुरधातुः उकारोपथः इगुपथः। तस्मात्
इगुबध ज्ञाप्रीगिरकः इति सूत्रेण कप्रत्यये ककारलोपे पुरः इति रूपं तस्य अग्रगमनरूपो अर्थः। नोपुरशब्दस्य तु स्तुत्यर्थत्वं वा नास्ति, अग्रगमनत्वरूपार्थवत्वं वा नास्ति। स्तुतिपूर्वक अग्रगमनत्वरूप अर्थः तत्र नास्ति। अपि तु नूपुरशब्दस्य आभरणविशेषः पादयोः धार्यमाणः आभरणविशेषः इत्येव नूपुरशब्दस्य अर्थः। एवम् अवयवार्थस्य भानाभावे सति समुदायात् अर्थस्य प्रतीतिः तादृशशक्तिः रूढिः उच्यते। तथा च मणिः इति नूपुरः इति रथन्तरः इत्यादि पश्चात् वक्ष्यते। तादृशशब्दानां रूढित्वम् उच्यते, रूढिशक्तिः तत्र। अथ योगः शास्त्रकल्पित अवयवार्थनिरूपिता शक्तिः योगः। शास्त्रकल्पित अवयवार्थनिरूपिता शक्तिः शास्त्रकारैः कल्पितानाम् अर्थानां तत्र भानं वर्तते। तन्निरूपिता या शक्तिः, तन्निरूपिता अवयवार्थनिरूपिता या शक्तिः सा शक्तिः योगः इति उच्यते। शास्त्रकारैः कल्पितानाम् अवयवार्थानां स्वीकारः तत्र वर्तते। तन्निरूपिता अवयवार्थनिरूपिता एव तत्र शक्तिः, सः शक्तिः योग इत्युच्यते। यथा पाचकादौ पाचकः इत्युच्यते। पाकं करोति इति पाचकः, पाकं करोति इति पाचकः पचुधातोः कप्रत्यये पाचकः इति रूपम्। तत्र यः पाकं करोति तस्यैव पाचकशब्देन व्यवहारः दृश्यते। यः पाकं करोति तस्यैव पुरुषस्य पाचकशब्देन व्यवहारः दृश्यते। तथा च अत्र अवयवार्थनिरूपिता एव शक्तिः। अवयवार्थः पाकं करोति इति विग्रहवाक्यम्, अवयवार्थः अवयवार्थनिरूपिता एव अत्र शक्तिः। पाकं कुर्वतः एव पाचकशब्देन व्यवहारः दृश्यते इत्यतः अवयवार्थनिरूपिता इति योगः इत्युच्यते। पुनः योगरूढः शास्त्रकल्पित अवयवार्थ अन्वित विशेष्यभूतार्थनिरूपिता शक्तिः योगरूढिः। शास्त्रकल्पित अवयवार्थ अन्वित शास्त्रकारेण कल्पितः अवयवार्थः तादृश अर्थेन अन्वित तादृशार्थेन सह विशेष्यरूप अर्थनिरूपित। विशेष्यरूपः अन्योपि कश्चित् अर्थः स्वीक्रियते। तादृशी शक्तिः योगरूढिः इत्युच्यते। शास्त्रकारैः कल्पिताः अवयवानाम् अर्थाः वर्तन्ते, तेषां भानमत्र वर्तते एव, परन्तु तदन्वितेन विशेषेण अर्थेन युक्तो भवति। अवयवानाम् अर्थः विद्यते, तेन सह कीदृशार्थोऽपि वर्तते, समुदायार्थोऽपि वर्तते। तादृशशक्तिः योगरूढिः। तथा च यौगिकार्थः समूहार्थः च वर्तते इति योगरूढिः इत्युच्यते। पङ्कजम् इति उदाहरणं। तत्र पङ्कजनिकर्तृ इति बोधः। पङ्कजशब्दात् पङ्कजनिकर्तृ इत्येव बोधः, परन्तु पद्ममेव बोधयति। पङ्कजनिकर्तृ इति बोधेऽपि पद्ममिति बोधः भवति, पद्मं विशेष्यते। पङ्कजं पङ्के जायते इति पङ्कजम् इति पङ्के इति सप्तम्यन्ते उपपदे जनीप्रादुर्भावे इति धातोः सप्तम्यां जनिर्डः इति डप्रत्यये पङ्कजमिति रूपम्। पङ्के जायते इति विग्रहे पङ्के इति सप्तम्यन्ते उपपदे जनिधातोः जनीप्रादुर्भावे इति धातोः डप्रत्यये पङ्कजमिति रूपम्। डप्रत्ययस्य कृत्प्रत्ययत्वात् कर्तृत्वम् अर्थः। तथा च पङ्कजनिकर्तृ इति अवयवार्थबोधः।
पङ्कजेनि कर्तृ जनिधातुः तत्र वर्तते डप्रत्ययस्य ड इति तत् कृत्प्रत्ययस्य कर्तृत्वम् अर्थः एवं पङ्कजनिकर्तृ इति अवयवार्थबोधः तेन सह पङ्कजशब्दः पद्मे एव प्रयुज्यते पङ्के जातेषु सर्वेषु वस्तुषु पङ्कजशब्दस्य प्रयोगः नास्ति अपि तु पद्मे एव प्रयोगः इत्यतः अवयवार्थभानेन सह विशेष्यस्य कस्यचन अर्थस्य बोधः अवयवार्थभानेन पङ्कजनिकर्तृत्वं सिद्ध्यति विशेष्यस्य कस्यापि बोधः तेन पद्ममेव अयं शब्दः बोधयति इति विशेष्यार्थश्च सिद्ध्यति एवम् अवयवार्थः वर्तते तेन सह विशेष्यार्थोऽपि कश्चन वर्तते इत्यतः योगरूढिः इति उच्यते तत्र अयं संशयः स्यात् योगरूढिः मास्तु तत्र यौगिक अर्थ एव स्वीक्रियतां पङ्के जायते इति पङ्कजम् इति यौगिक अर्थ एव स्वीक्रियताम् एवं तर्हि शैवलादीनामपि पङ्कजशब्देन व्यवहारः स्यात् पद्ममिति अर्थः कथं सिद्ध्यति इति चेत् लक्षणया अस्तु पद्मबोधः लक्षणया अस्तु इति कश्चन संशयः एवं संशयः स्यात् इति मत्वा तत्परिहारः उच्यते पद्मे अनुपपत्तिप्रतिसन्धानं सम्बन्धप्रतिसन्धानं च विना न लक्षणावसरः अत्र लक्षणायाः अवसर एव नास्ति लक्षणाबीजमेव अत्र नास्ति लक्षणनामकः पदार्थः इति वक्ष्यते इदानीं न ज्ञातं भवति लक्षण अनुपपत्तिप्रतिसन्धानं लक्षणाबीजम् इति वक्ष्यते अनुपपत्ति अस्य कस्यापि शब्दस्य प्रयोगे तस्य अर्थनिर्णये अनुपपत्तिः स्यात् गङ्गायां घोषः इत्युच्यते गङ्गायां घोषः इत्युक्तौ गङ्गाशब्देन शक्त्या लब्धः अर्थः नदीरूपजलप्रवाहः घोष इत्यस्य आभीरपल्ली इत्यर्थः आभीरपल्ली कुत्र न भवति गङ्गा अधिकरण्यका न भवति गङ्गायां न भवति इत्यतः तत्र अन्वयानुपपत्तिः अस्ति अन्वयानुपपत्तिदर्शनात् तद् परिहाराय प्रतिसन्धानं परिहारः तत्परिहाराय तत्र लक्षणं स्वीक्रियते गङ्गातीरे घोषः इति गङ्गातीरे घोषः भवति तत्र अन्वयानुपपत्तिः नास्ति एवञ्च लक्षणा कुत्र स्वीक्रियते लक्षणायाः बीजम् उच्यते अनुपपत्तिप्रतिसन्धानं लक्षणाबीजम् इति यत्र अर्थस्य अनुपपत्तिः भवति तादृश अनुपपत्ति परिहाराय लक्षणा स्वीक्रियते यत्र अन्वयानुपपत्तिः नास्ति तत्र तु लक्षणा न स्वीक्रियते गङ्गायां घोषः इत्युक्तौ गङ्गाधरण्यकः घोषः न सम्भवति इत्यतः तत्र गङ्गायां घोषः न सम्भवति इत्यतः तत्र लक्षणा स्वीकृता अत्र तु पङ्कजशब्दस्य पद्मम् इत्यर्थस्वीकारे अन्वयानुपपत्तिः नास्ति कुतः अन्वयानुपपत्तिः नास्ति पद्मं पङ्के जायते इति पङ्कजम् इति यौगिकार्थः स्वीक्रियते तत्र अन्वयानुपपत्तिः नास्ति कुतः अन्वयानुपपत्तिः नास्ति पङ्के जातं भवति पङ्कजं भवति पद्मे अनुपपत्तिः नास्ति कुतः पद्मं पङ्के जायते इत्यतः तत्र अन्वयानुपपत्तिः नास्ति अन्वयानुपपत्त्यभावे तद् प्रतिसन्धानमपि तत्परिहारोऽपि न स्वीकरणीयः अतः लक्षणायाः बीजमेव तत्र नास्ति इति नात्र लक्षणा स्वीकर्तुं शक्या इति तथा च अत्र पूर्वपक्षः आसीत् योगरूढिः मास्तु तत्र यौगिकार्थ एव स्वीक्रियताम् यौगिकार्थस्वीकारे शैवलादो अधिव्याप्तिवारणाय किमुच्यते पद्मे लक्षणा स्वीक्रियताम् इति चेत् पङ्कजशब्दस्य
പത്മേ ലക്ഷണാന ഭവതി. പങ്കജശബ്ദസ്യ പങ്കേ ജായതേ ഇതി പങ്കജം ഇതി യൗകികാർത്ഥസ്വീകാരേ പത്മമപി പങ്കേ ജായതേ ഇത്യതഃ തത്ര അന്വയാനുപപത്തിഃ നാസ്തി. അന്വയാനുപപത്യഭാവാത് തത്ര ലക്ഷണ സ്വീകർത്തും ന ശക്യത്തെ. അതഃ തത്ര യൗകികാർത്ഥത്വം രൂഢ്യർത്ഥത്വം ച സ്വീകർത്തവ്യം ഇതി. അന്യദപി ഉച്യത്തെ സംബന്ധപ്രതിസന്ധാനം. ശക്യസംബന്ധപ്രതിസന്ധാനം. ശക്യഃ അർത്ഥഃ ശക്ത്യാ ലബ്ധഃ അർത്ഥഃ പങ്കാത് പങ്കേ ജാതം ഇതി. തസ്യ കിം നാസ്തി അനുപപത്തിഃ നാസ്തി. അതഃ പ്രതിസന്ധാനമപി നാസ്തി. ശക്ത്യാ ലബ്ധഃ അർത്ഥഃ പങ്കേ ജാതം ഇതി പങ്കേ ജായതേ ഇതി. തസ്യ അനുപപത്തിഃ നാസ്തി. പത്മം പങ്കേ ഏവ ജായതേ. അതഃ ശക്യാർത്ഥേന ശക്ത്യാ ലബ്ധസ്യ അർത്ഥസ്യ അനുപപത്തിഃ നാസ്തി. തസ്യ പ്രതിസന്ധാനമപി നാവശ്യകം. അതഃ തത്ര ലക്ഷണാന സ്വീക്രിയത്തെ യോഗരൂഢിരേവ സ്വീക്രിയത്തെ ഇതി. ലക്ഷണാവസരഃ ക്വചിത് താൽപര്യഗ്രാഹകവശാത് കേവലരൂഢ്യർത്ഥസ്യ കേവല യോഗാർത്ഥസ്യ ച ബോധഃ. തഥാപി യദ്യപി ലക്ഷണാന സ്വീക്രിയത്തെ തഥാപി കിം ആവശ്യകം ഭവതി? കഥാചിത് ലക്ഷ്യാർത്ഥസ്യ ബോധഃ കഥാചിത് തു ശക്യാർത്ഥസ്യ ബോധഃ ഇതി വക്തവ്യം. സർവത്രാപി യോഗരൂഢി ഇതി വക്തും ന ശക്യത്തെ. പങ്കജശബ്ദേ ഉച്ചാര്യത്തെ. പങ്കജശബ്ദാത് സർവഥാ യോഗരൂഢ്യാ അർത്ഥഃ ജായത്തെ. യോഗരൂഢ്യാ ഉദാഹരണം ഭവതി ഇതി വക്തും ന ശക്യത്തെ. കുതഃ? കഥാചിത് യൗകികാർത്ഥസ്യാപി പ്രതീതിഃ സ്യാത്. കഥാചിത് തു രൂഢ്യർത്ഥസ്യ ഏവ പ്രയോഗഃ ഏവ പ്രതീതിഃ സ്യാത്. അതേവ നൈയായികാനാം താദൃശഃ ശബ്ദഃ താദൃശഃ സംശയഃ ജാതഃ. ലക്ഷണാസ്തു ഇതി സംശയഃ ജാതഃ അനേനൈവ കാരണേന. അത്ര കിമുച്യത്തെ? കഥാചിത് കേവല രൂഢിരേവ സ്വീക്രിയത്തെ കഥാചിത് കേവല യൗകികാർത്ഥ ഏവ സ്വീക്രിയത്തെ ഇത്യുച്യത്തെ. കുത്ര രൂഢിഃ കേവല രൂഢിഃ സ്വീക്രിയത്തെ? ഭൂമൗ പങ്കജമുൽപ്പന്നം ഇത്യുച്യത്തെ. ഭൂമൗ പങ്കജം ഉൽപ്പന്നം. ഭൂമൗ പങ്കജമുൽപ്പന്നം ഇത്യുക്തൗ തത്ര ഭൂമേഃ കിം നാസ്തി? പങ്കത്വം നാസ്തി. പങ്കേ ജാതത്വം അത്ര പങ്കജസ്യ നാസ്തി. ഭൂമൗ പങ്കജമുൽപ്പന്നം ഇത്യുക്തൗ പങ്കേ ജാതത്വം അസ്യ പങ്കജസ്യ നാസ്തി. അതഃ അത്ര പങ്കജശബ്ദസ്യ രൂഢ്യർത്ഥത്വമേവ സ്വീക്രിയത്തെ. തദ്വത് കക്ലാര കൈരവപദേഷ്വപി പങ്കജേഷു ഇത്യുച്യത്തെ. തത്ര യൗകിക ഏവ അർത്ഥഃ സ്വീക്രിയത്തെ. കക്ലാര കൈരവപദേഷു ഇവ പങ്കജേഷു. കക്ലാരം സൗഗന്ധികം, കൈരവം കുമുദം ഇത്യാദിഷു പങ്കജേഷു ഇത്യുച്യത്തെ. തത്ര തേഷാം പങ്കജാതത്വം വർത്തത്തെ. കിന്തു കിം നാസ്തി? പത്മാർത്ഥത്വം നാസ്തി. കൈരവാദീനാം പങ്കജാതത്വം വർത്തത്തെ. തഥാ ച പങ്കജം ഭവതി. യൗകികാർത്ഥേന പങ്കജം ഭവതി. അതഃ തത്ര യൗകികാർത്ഥ ഏവ സ്വീക്രിയത്തെ. തത്ര പത്മാർത്ഥത്വം നാസ്തി. അതഃ രൂഢിഃ ന സ്വീക്രിയത്തെ. एवञ्च किमुच्यते पङ्कजशब्दस्य पङ्कजशब्दः योगरूढिवृत्तेः उदाहरणम् इति उक्तम्। तथापि कदाचित् पङ्कजशब्दः केवलरूढ्यर्थः भवति। भूमौ पङ्कजमुत्पन्नम् इत्यत्र तत्र पङ्काभावात् पङ्कजातत्वभावात् तत्र यौगिकार्थः न युज्यते। कक्लारकैरवपदेषु पङ्कजेषु इत्यत्र तु पङ्काद जातत्वं वर्तते। कैरवादीनां पङ्काद पङ्के जातत्वं वर्तते। पङ्के जातत्वात् यौगिकार्थः तत्र युज्यते। पद्मत्वभावात् रूढ्यर्थः न युज्यते। अतः कक्लारकैरवपदेषु इत्यादौ यौगिकार्थत्वं स्थलकमलिनं स्थलपङ्कजम् इत्यादौ तु भूमौ पङ्कजम् इत्यादौ तु किमुच्यते रूढ्यर्थ एव उच्यते इति। एवञ्च एतत् सर्वं स्पष्टं चेदम् आर्हात् इति सूत्रे भाष्ये स्पष्टं च इदम्
योगरूढिरपि स्वीक्रियते इत्यत्र योगरूढिः स्वीक्रियते लक्षणात् अत्र न स्वीक्रियते इत्यत्र आर्हादगोबुच्छ संख्यापरिमाणात् ठक् इति सूत्रम् आर्हादगोबुच्छ संख्यापरिमाणात् ठक् इति सूत्रे संख्या इत्यनेनैव सिद्धे परिमाणग्रहणं किमर्थम् इति भाष्ये संशयो जातः संख्याग्रहणेनैव सिद्धे परिमाणग्रहणं किमर्थं संख्या अपि परिमाणं भवति अतः परिमाणग्रहणं किमर्थम् इति प्रश्ने परिमाणग्रहणं तत्र योगरूढिः इत्युक्तं परितो मानं परिमाणम् इति यौगिकार्थः स्वीक्रियते तेन सह प्रस्थं द्रोणः इत्यादि पदार्थानां ग्रहणं भवति इति योगरूढिः परिमाणशब्दः इत्युक्तं परिमाणशब्दस्य किं प्रयोजनं संख्या इत्यनेनैव सिद्धे परिमाणग्रहणं किमर्थम् इति संशये जाते भाष्ये उक्तं परितोमानं परिमाणम् इति विग्रहस्वीकारेण यौगिकार्थः तत्र वर्तते तथापि द्रोणादि पदार्थे एव तद् प्रयुज्यते इति रूढ्यर्थत्वमपि भवति तथा च अयं योगरूढिः इत्युच्यते तथा च योगरूढिः स्वीक्रियते न लक्षणया सिद्ध्यति योगरूढिः स्वीक्रियते इत्यत्र भाष्यप्रामाण्यमपि वर्तते तथा च शक्तिः रूढिशक्तिः मणिनूपुरादौ योगशक्तिः पाचकादौ योगरूढिः पङ्कजादौ तत्र अवयवार्थस्य भानं विना समुदायात् अर्थप्रतीतिः तत्र रूढिः अवयवार्थेन अर्थप्रतीतिः सः योगः अवयवार्थेन सहित समुदायात् कश्चन अर्थप्रतीतिः तत्र योगरूढिः इति उक्तं भवति अथ इदानीं सा च शक्तिः त्रिधा इत्युक्त्वा शक्तेः त्रिप्रकारकत्वम् उक्तं तथापि चतुर्थप्रकारः कश्चित् वर्तते इति उच्यते अनन्तरेण भागेन अश्वगन्धादिपदम् ओषधिविशेषे रूढम् अश्वसम्बन्धिगन्धवत्तया वाजिशालाबोधे यौगिकम् इति इदं यौगिकरूढम् उच्यते तथा च यौगिकरूढम् इति चतुर्थः अपि विभागः शक्तेः वर्तते यौगिकरूढम् इति चतुर्थः विभागः कस्य वर्तते शक्तेः वर्तते तत्र अश्वगन्धशब्दः आयुर्वेदे औषधविशेषे रूढं भवति कुतः रूढं भवति तत्र तस्मिन् औषधे अश्वस्य गन्धः नास्ति औषधस्य गन्धाभावात् अश्वस्य गन्ध इव गन्धः यस्य सः इति तत्र विग्रहः कर्तुं न शक्यते यौगिकार्थः वक्तुं न शक्यते अश्वस्य गन्धाभावात् अश्वगन्धशब्दः ओषधिविशेषः अश्वगन्धी अश्वगन्धारिष्टः इत्यादि अस्माभिः दृश्यते तत्र ओषधिविशेषे च अश्वस्य गन्धं नास्ति अतः यौगिकार्थः न स्वीक्रियते अतः तत्र रूढः अश्वशालायां तु अश्वसम्बन्धात् अश्वशालायाम् अश्वस्य गन्ध इव गन्धः वर्तते अश्वगन्धायां वाजिशालायाम् अश्वस्य गन्धः वर्तते अश्वैः सम्बन्धात् तत्र अश्वस्य गन्धः वर्तते अतः तत्र यौगिकार्थः स्वीक्रियते तथा च अश्वगन्धशब्दः ओषधिविशेषे रूढं भवति अश्वशालायां वाजिशालायां तु यौगिकं भवति इत्यतः तादृशशक्तिः यौगिकरूढः इत्युच्यते यौगिकरूढः इत्युच्यते तत्र उदाहरणान्तरमपि उच्यते एवं मण्डपपदं गृहविशेषे रूढं
മണ്ഡപാനകർത്തരി യൗകികം ഇതി. ഏവമേവ മണ്ഡപപദം യൗകികരൂഢം ഭവതി. മണ്ഡപം അസ്മാഭിः ശ്രുതം ദൃഷ്ടം ച ഭവതി. ഗൃഹവിശേഷः തത്ര നമസ്കാരമണ്ഡപം വർത്തते ഇത്യാദി. മണ്ഡപശബ്ദः ഗൃഹവിശേഷേ രൂഢം ഭവതി. മണ്ഡശബ്ദस्य മദ്യമിത്യर्थः വർത്തते. तथा च मण्डं पिबतीति मण्डपः इत्युक्तौ मद्यपः इत्यर्थः सिद्ध्यति. सः योगशक्त्या सिद्ध्यति. तथा च मण्डपशब्दस्य गृहविशेषत्वे रूढिः मण्डं पिबतीति मण्डपः इति मद्यपानकर्तरि यौगिकश्च भवति इति यौगिकरूढः. इदानीम् अयं प्रष्टव्यः. योगरूढिः पूर्वमुक्ता, इदानीं तु यौगिकरूढः उक्तः. अनयोः को भेदः इति. योगरूढिः तत्रापि अर्थद्वयं वर्तते. यौगिक अर्थः वर्तते, रूढ्यर्थोऽपि वर्तते. पद्मम् इत्यादौ पङ्के जातमिति यौगिकार्थः वर्तते, पद्ममिति रूढ्यर्थश्च वर्तते. अत्रापि अश्वगन्धशब्दस्य रूढ्यर्थत्वं वर्तते, अश्वशालायां यौगिकार्थत्वं च वर्तते. मण्डपशब्दस्यापि गृहार्थत्वं वर्तते रूढ्या, मण्डपानकर्तृत्वं च वर्तते योगशक्त्या. एवं च अनयोः मिथः को भेदः इति चेत् पूर्वोक्ते योगरूढि इत्यत्र योगेन यः अर्थः उक्तः स एव रूढ्यापि उच्यते. पङ्के जातं पङ्कजं, पङ्के जायते इति पङ्कजम् इत्यनेन किम् उक्तं? पद्ममेव उक्तं. तथा च रूढ्या पद्मं, यौगिकेन अपि पद्मं. तथा च योगशक्त्या रूढिशक्त्या च तत्र एक एव अर्थः, पद्मरूपः एक एव अर्थः. अत्र तु रूढिस्वीकारे, अत्र तु अश्वगन्धशब्दस्य रूढिस्वीकारे ओषधिविशेषः, यौगिकस्वीकारे तु अश्वशाला. एवं मण्डपशब्दस्यापि योगस्वीकारे गृहबोधकं, गृहविशेषबोधकं, यौगिकस्वीकारे तु मद्यपानकर्तरि शक्तम् इति अर्थभेदः वर्तते. यौगिकार्थात् रूढ्यर्थस्य भेदः वर्तते. पूर्वोक्ते तु भेदः नास्ति, एकस्यैव वस्तुनः ग्रहणं भवति इति. योगरूढिः यौगिकरूढात् भिन्न एव. एवं चतुर्था शक्तिरपि उक्ता. अथ इदानीं बहु अर्थाः शब्दाः वर्तन्ते. शब्दानाम् एकस्यैव शब्दस्य बहवः अर्थाः विद्यन्ते. तत्र तत्र कस्य अर्थस्य ग्रहणं भवति इति संशयः स्यात्. तत्र शक्तिनियामकत्वं कश्चित् वक्तव्यम्. अस्मिन् अर्थे अस्य शब्दस्य शक्तिः तत्तद् प्रकरणादिकम् उच्यते. तत्र अस्य शब्दस्य अस्मिन् अर्थे शक्तिः अन्यत्र नास्ति इति किं वक्तव्यं? शक्तिनियामकत्वं वक्तव्यं. केन केन प्रकारेण, केन केन निमित्तेन शक्तिनियामकत्वं भवति इति अत्र उच्यते. सैषा शक्तिः संयोगादिभिः नानार्थेषु नियम्यते. सा शक्तिः, पूर्वोक्ता शक्तिः, नानार्थेषु शब्देषु विषयेषु, नानार्थबोधकेषु शब्देषु विषयेषु संयोगादिना नियम्यते. शक्तिनियामकः संयोगादयः.
തദുക്തം ഹരിണ സംയോഗോ വിപ്രയോഗശ്ച സാഹചര്യം വിരോധിത അർത്ഥപ്രകരണം ലിംഗം ശബ്ദസ്യ അന്യസ്യ സന്നിധിഃ സാമർഥ്യം ഔചതീർ ദേശകാലോ വ്യക്തി സ്വരാദയഃ ശബ്ദാർത്ഥസ്യ അനവച്ഛേദേ വിശേഷസ്മൃതി ഹേതവഃ ഇതി. ശബ്ദാർത്ഥസ്യ അനവച്ഛേദേ വിശേഷസ്മൃതി ഹേതവഃ. കഥം അനവച്ഛേദः ഭവതി? ബഹുഷു അർത്ഥേഷു അയം ശബ്ദः പ്രയുജ്യത്തെ ഇത്യതः തത്ര ശബ്ദാർത്ഥസ്യ അനവച്ഛേദः ശബ്ദസ്യ അർത്ഥ അവച്ഛേദः ന ഭവതി. അയം ശബ്ദः അസ്മിന്നേവ പ്രവർത്തते അസ്യൈവ അർത്ഥസ്യ ബോധകः ഇതി നാസ്തി. തത്ര നിയാമകത്വം വർത്തते. ശക്തി നിയാമകത്വം ക്രിയത്തെ സംയോഗാദിഭിः. സംയോഗः പ്രസിദ്ധः സംബന്ധः സർവൈः ജ്ഞായते. വിപ്രയോഗः സംയോഗസ്യ വിച്ഛേദः വിപ്രയോഗः സംയോഗോ വിപ്രയോഗശ്ച സാഹചര്യം സാഹചര്യശബ്ദസ്യ സഹചരതീതി സഹചരः തസ്യ ഭാവः സാഹചര്യം ഇതി വക്തും ശക്യത്തെ. പരന്തു അത്ര ഗ്രന്ഥകർത്ര ഉച്യത്തെ സാദൃശ്യമേവ സാഹചര്യശബ്ദേന ഉച്യത്തെ. കുതः സദൃശയോരേവ സാഹചര്യം ഭവതി സദൃശയോരേവ സഹചരണം ഭവതി ഇത്യതः ന കേവലം സഹചരതീതി സഹചരः തസ്യ ഭാവः ഇതി ന സ്വീക്രിയത്തെ അപിതു സാദൃശ്യം അപി സ്വീക്രിയത്തെ ഇതി. സാഹചര്യം വിരോധിത പരസ്പര വിരോധः സാഹചര്യം വിരോധിത അർത്ഥः അർത്ഥശബ്ദസ്യ അർത്ഥം പശ്ചാത് ഉദാഹരണേന വ്യക്തം ഭവിഷ്യതി. പ്രകരണം പ്രകരണം ഭോജനാദി പ്രകരണം. ലിംഗഃ ലിംഗശബ്ദസ്യ സംയോഗ അതിരിക്തഃ സംയോഗസംബന്ധ അതിരിക്തഃ ഇതരവ്യാവർത്തകഃ ധർമ്മവിശേഷഃ. സംയോഗസംബന്ധ അതിരിക്തഃ ഇതരവ്യാവർത്തകഃ ധർമ്മവിശേഷഃ ലിംഗശബ്ദേന ഉച്യത്തെ. നതു പുല്ലിംഗ സ്ത്രീലിംഗാദി. ലിംഗം ഇതരവ്യാവർത്തകഃ ധർമ്മവിശേഷഃ തദപി ഉദാഹരണേന സ്പഷ്ടം ഭവിഷ്യതി. ലിംഗം ശബ്ദസ്യ അന്യസ്യ സന്നിധിഃ അന്യസ്യ ശബ്ദസ്യ സന്നിധിഃ. അന്യസ്യ ശബ്ദസ്യ യത്ര അർത്ഥബോധേ സംശയഃ നാസ്തി താദൃശസ്യ അന്യസ്യ സന്നിധിഃ. അന്യസ്യ സന്നിധിഃ ഇത്യുക്തോ പ്രയോജനം നാസ്തി. യസ്യ ശബ്ദസ്യ അർത്ഥബോധേ സംശയഃ നാസ്തി താദൃശസ്യ അന്യസ്യ ശബ്ദസ്യ സന്നിധിഃ. സന്നിധിഃ സാമർഥ്യം സാമർഥ്യം വൈയാകരണൈः ജ്ഞായते एव സാമർഥ്യം. യസ്യ വൈയർത്ഥ്യം ഭവതി തസ്യൈവ സാമർഥ്യം. एवं कश्चन प्रयोगस्य कश्चन शब्दस्य वैयर्थ्यं जायते वैयर्थ्ये च तस्य सामर्थ्यं वर्तते. तस्य तादृशसामर्थ्यात् अर्थप्रतीतिः जायते. सामर्थ्यम् औचित्यमेव. देशः कालः व्यक्तिः व्यक्तिशब्दस्य लिङ्गम् अर्थः. पुल्लिङ्गः स्त्रीलिङ्गः इत्यादयः व्यक्तिशब्देन उच्यते. व्यक्तिः स्वरादयः स्वര ഉദാത്താദയഃ ഏതേ സർവേ അസ്മിൻ അയം ശബ്ദഃ അത്ര പ്രകരണേ കസ്മിന്നർത്ഥേ പ്രയുജ്യതേ ഇത്യത്ര നിയാമകാഃ ഭവന്തി. ഏതേ നിയാമകാഃ ഭവന്തി ഇതി. തദേ ഉച്യതേ ഏതേ സംയോഗാദയോ നാനാർത്ഥേഷു ശബ്ദേഷു ശബ്ദാർത്ഥസ്യ അനവച്ഛേദേ സന്ദേഹേ തത് അപകരണദ്വാര വിശേഷാർത്ഥനിർണയാർത്ഥാഃ ഇതി തദർത്ഥഃ. ഏതേ സംയോഗാദയോ നാനാർത്ഥേഷു ശബ്ദേഷു പ്രയുക്തേഷു ശബ്ദാർത്ഥസ്യ അനവച്ഛേദേ ശബ്ദാർത്ഥസ്യ സന്ദേഹേ ജാതേ അത്ര അയം ശബ്ദഃ കസ്മിന്നർത്ഥേ പ്രയുക്തഃ ഇതി സന്ദേഹേ ജാതേ തന്നിവാരണദ്വാര സന്ദേഹ നിവാരണദ്വാര കിം ഭവതി ശബ്ദാർത്ഥസ്യ നിർണായകഃ ഭവതി ഇത്യർത്ഥഃ.
उदाहरणानि ग्रन्थकारेणैव उच्यते। संयोगविभागयोरुदाहरणं सवत्सा धेनुः अवत्सा धेनुः इति। संयोगविभागयोरुदाहरणं तथा च संयोगस्य उदाहरणं सवत्सा धेनुः इति। धेनुशब्दस्य बहवः अर्थाः उक्ताः। अत्र तु मया एक एव उच्यते। तत्र धेनुशब्दः मृगस्त्री इत्यर्थे प्रयुज्यते। मृगविशेष स्त्री इत्यर्थे प्रयुज्यते। तद् वत्सशब्दस्तु गोपोदके वर्तते। तथा च वत्ससादृश्यात् तत्र इदमपि वक्तव्यम्। एवमपि अभिप्रायः वर्तते, अन्योपि अभिप्रायः वर्तते। धेनुशब्दः नवप्रसूदायां वर्तते। नवप्रसूदायाम् इत्युक्तौ नवप्रसूदायां मृगस्त्रियां वर्तते। सामान्येन मृगस्त्रियां वर्तते इति अभिप्रायः वर्तते, तद् न अत्र उच्यते, एकमेव उच्यते। तत्र च धेनुशब्दः नवप्रसूदायां मृगस्त्रियां वर्तते। वत्सशब्दश्च गोपोदके प्रसिद्धः। तथा च वत्सशब्दसादृश्यात् वत्सशब्दसंयोगात् अत्र धेनुः नवप्रसूदा गौः, न नवप्रसूदा कापि मृगी, अपि तु नवप्रसूदा गौः इत्यर्थः सिद्ध्यति। विप्रयोगेणापि अवल्सा धेनुरनीयताम्। अवल्सा धेनुः इति वत्सविप्रयोगः। वत्ससंयोगात् यथा नवप्रसूदायाः गोः ग्रहणं तद्वत् वत्सविप्रयोगादपि गोः ग्रहणं भवति, गोरेव ग्रहणं भवति। कुतः? यस्य संयोगः अस्ति, यत्र संयोगः अस्ति तत्रैव विप्रयोगः भवति। गोः एव वत्सः संयोगः वर्तते, अतः गोरेव किमस्ति, वत्सविप्रयोगोऽपि वर्तते। गोः वत्सशब्दस्य गोपोदकः गोशिशुः इत्यर्थः। तथा च यत्र वत्सस्य संयोगः अस्ति तत्रैव वत्सस्य विप्रयोगोऽपि स्यात्। तथा च सवत्साधेनुः इत्यत्र वत्ससंयोगात् यथा धेनुशब्देन गोः बोधः तद्वत् अवत्साधेनुः इत्यत्र वत्सविप्रयोगात् नवप्रसूदायाः गोः एव बोधः। केषाञ्चिन् मते तु नवप्रसूदायां गवि धेनुशब्दः प्रयुज्यते। एवं च तत्र अस्य उपयोगः नास्ति, संयोगविप्रयोगयोः उपयोगः नास्ति। नवप्रसूदायां गवि एव धेनुशब्दस्य प्रयोगः, न तु अन्यस्मिन् मृगे इति। तदानीम् एवं तादृशः अभिप्रायः तर्हि सशङ्खचक्रो हरिः, अशङ्खचक्रो हरिः इति उदाहरणं वक्तव्यम्। सशङ्खचक्रो हरिः, शङ्खचक्रसहितः हरिः इति शङ्खचक्रयोः संयोगात् हरिशब्दस्य विष्णुः इत्यर्थः। अशङ्खचक्रो हरिः इत्यत्र शङ्खचक्रयोः विप्रयोगेऽपि हरिशब्दस्य क एव अर्थः, विष्णुरित्येव अर्थः। यत्र संयोगः तत्रैव विप्रयोगः इत्यतः विष्णुरित्येव अर्थः, न तु अर्थान्तरं तत्र गम्यते। एवं राजानम् इत्यादिकं दृष्ट्वा किमुच्यते, अयम् अशङ्खचक्रो हरिः इत्युच्यते, सम्यक् भवति। राजानं दृष्ट्वा किमुच्यते, अयम् अशङ्खचक्रो हरिः इति उक्तौ को अर्थः गम्यते, अयं विष्णुरेव भवति, तस्य हस्ते शङ्खचक्रादिकं नास्ति इत्येव विशेषः इति। संयोगो विप्रयोगश्च साहचर्यं। साहचर्यस्य उदाहरणमुक्तं रामलक्ष्मणौ इति। किं साहचर्यं? रामाः बहवः, त्रयः वर्तन्ते, लक्ष्मणः एक एव, अतः एक एव अन्ये लक्ष्मणाः भवन्ति। अत्र तु प्रकरणे एक एव,
तत्र च अतः लक्ष्मणशब्दे अर्थसंशयः नास्ति, रामशब्दे अर्थसंशयः वर्तते। को रामः, दाशरथिः वा भार्गवरामो वा इत्यादि संशयः तत्र वर्तते। तत्र साहचर्यं, कस्य साहचर्यं, लक्ष्मणस्य साहचर्यं, लक्ष्मणसादृश्यं। केन प्रकारेण सादृश्यं, दशरथपुत्रत्वेन सादृश्यं। रामलक्ष्मणयोः मिथः दशरथपुत्रत्वेन सादृश्यं वर्तते। तथा च लक्ष्मणरूपसादृश्यात् अत्र रामशब्देन कस्य ग्रहणं, दशरथपुत्रस्यैव ग्रहणं, श्रीरामस्यैव ग्रहणं, दाशरथेरेव ग्रहणम् इति सिद्ध्यति। साहचर्यं सादृश्यं सदृशोरेव सह प्रयोगः इति पूर्वमेव उक्तः सः अर्थः। विरोधिता, विरोधितायाः उदाहरणं रामार्जुनगतिस्तयोः इत्युच्यते। तयोः रामार्जुनगतिः, रामार्जुनयोः या गतिरासीत् सा एव अनयोः इत्युच्यते। तत्र कः रामः कः अर्जुनः, द्वौ अर्जुनौ वर्तते, रामाः बहवः। तथा च उभयत्रापि संशयः, कः रामः कः अर्जुनः, तयोः का गतिः इति। तत्र विरोधः सहायो भवति। कार्तवीर्यार्जुनः परशुरामश्च परस्परं विरोधिनौ, अतः अत्र विरोधात् कार्तवीर्यार्जुनस्य परशुरामस्य च परस्परं विरोधात् कार्तवीर्यार्जुनपरशुरामयोः ग्रहणं, तयोः गतिः अनयोरपि भवति। तयोः यका गतिः विरोधः सा गतिः अनयोरपि भवति इत्युच्यते। साहचर्यं विरोधिता प्रकरणं, साहचर्यं विरोधिता अर्थः, अर्थः पदार्थः इति अत्र ग्रन्थकारेण उच्यते। अर्थः पदार्थः समीपे प्रयुज्यमानस्य यस्य कस्यापि शब्दस्य अर्थात् अर्थबोधात् यत्र संशयनिवृत्तिः तत्र अर्थः इति, अर्थः इति अर्थः इति किमुच्यते, शक्तिनियामकत्वम् उच्यते। समीपे प्रयुज्यमानस्य कस्यापि पदार्थस्य तस्य पदार्थस्य शक्त्या अत्र कः अर्थः इति वक्तुं शक्यते। तत्र उदाहरणम् उक्तम्, अञ्जलिना जुहोति, अञ्जलिना सूर्यम् उपतिष्ठते इति। अञ्जलिशब्दः, अञ्जलिशब्दः अङ्गुलीनां सङ्कोचेन एतादृश आकृत्य अञ्जलिशब्दः वर्तते। अङ्गुलीनां विवृतत्वेन एतादृश आकृत्या अपि अञ्जलिशब्दः वर्तते। तत्र कस्य ग्रहणम् इति संशयः। अञ्जलि, अञ्जलिशब्दस्य अञ्जलिशब्दस्य आकृतिविशेषः वर्तते। कदाचित् अङ्गुलीनां सङ्कोचेन कश्चन आकृतिविशेषः, कदाचित् तु अङ्गुलीनां विवृतत्वेन कश्चित् आकारविशेषः। कः आकृतिविशेषः स्वीकर्तव्यः इति चेत् अञ्जलिना जुहोति इत्युच्यते। तदा समीपं प्रयुज्यमानशब्दः जुहोति इति। जुहोतिशब्दसत्वात् जुहोतिशब्दस्य अर्थज्ञानात् अञ्जलेः आकृतिविशेषोऽपि ज्ञातुं शक्यते। जुहोतिशब्दस्य अर्थज्ञानात् जुहोति कथं भवति, एतादृशरीत्या जुहोति भवति। तथा च जुहोतिरूप जुहोतेः अर्थज्ञानात् कस्य अर्थज्ञानं भवति, अञ्जलिविशेषस्यापि अर्थज्ञानं भवति। तद्वत् अञ्जलिना सूर्यम् उपतिष्ठते इत्युच्यते। अञ्जलिना सूर्यम् उपतिष्ठते, अञ्जलिना सूर्यम् उपतिष्ठते इत्यत्र सूर्यम् उपतिष्ठते इति पदस्य
ജ്ഞാനാത് അത്ര അഞ്ജലിശബ്ദസ്യ അങ്കുലി സങ്കോചയേവ അർത്ഥഃ ഇതി ജ്ഞായതേ. एवञ्च तत्र अञ्जलेः आकारः कथम् इति संशयः जातः. तत्र होमरूप अर्थस्य ज्ञानात् अञ्जलिना जुहोति इत्यत्र अर्थज्ञानं भवति. अञ्जलिना सूर्यमुपतिष्ठते इत्यत्र सूर्यमुपतिष्ठते इत्यस्य ज्ञानात् अञ्जलेः आकृतिविशेषस्य ग्रहणं भवति इति च अर्थ इत्यनेन उच्यते. अर्थः प्रकरणं प्रकरणं ज्ञायतेव. भोजनरूपे प्रकरणे अश्वमानय सैन्धवमानय इत्युच्यते. तत्र भोजनरूपेण प्रकरणेन सैन्धवशब्दस्य लवणम् इत्यर्थः बुध्यते. सिन्धोः जातं सिन्धोः जातः सैन्धवः तं सैन्धवम् आनय इत्युच्यते. तत्र भोजनरूपेण प्रकरणेन लवणस्य ग्रहणं. यात्रारूपे सन्दर्भे तु सैन्धवमानय इत्युक्तौ अश्वस्य तत्र ग्रहणं भवति. यात्रायाम् अश्वस्यैव उपयोगः. अतः यात्रारूपेण प्रकरणेन अश्वस्य ग्रहणं भवति. सिन्धुदेशे जातः सैन्धवः अश्वः. पूर्वत्र तु सिन्धौ जातः लवणम्. अत्र तु सिन्धुदेशे जातः सैन्धवः अश्वः इति प्रकरणं वर्तते. प्रकरणस्य अभिधानियामकत्वं वर्तते. प्रकरणस्य अभिधानियामकत्वम् अस्माभिः बहुत्र श्रुतः. प्रकरणं लिङ्गमपि अर्थस्य कार्यं यथा उक्तं तद्वदेव भवति. अत्र अक्ताः शर्कराः उपदधाति इत्यादौ तेजो वै घृतम् इति घृतस्तुतिरूपलिङ्गात् अक्ताः इत्यस्य घृतसाधनक अञ्जनपरत्वम्. अक्ताः शर्कराः उपदधीत इत्युच्यते. शर्कराः पाषाणखण्डाः. तत्र अक्ताः शर्कराः अञ्जनद्रव्यं तत्र वर्तते. प्रस्तरणं तत्र वर्तते. तदेव अञ्जनद्रव्यम्. अञ्जनद्रव्यं तैलं भवति, घृतं च भवति. पाषाणखण्डान् अञ्जलेन प्रस्तरितुं शक्यते. अञ्जलस्य तैलस्य तत्र प्रस्तरणं कर्तुं शक्यते. घृतेनापि तत्र प्रस्तरणं कर्तुं शक्यते. अत्र कस्य ग्रहणम्? अत्र अञ्जनद्रव्यं तैलं वा स्यात् घृतं वा स्यात् इति संशयः. यागादावेद एव प्रयुज्यते. अतः तत्र अञ्जनं तैलं वा स्यात् घृतं वा स्यात् इति संशयः. तत्र लिङ्गं वर्तते. कीदृशं लिङ्गं वर्तते? लिङ्गं वर्तते तेजो वै घृतं, न आयुर्घृतं, तेजो वै घृतम् इति लिङ्गं वर्तते. कीदृशं लिङ्गं? तेजो वै घृतम् इत्यनेन घृतस्य प्रशस्तिः उच्यते, प्राधान्यम् उच्यते, घृतस्तुतिः वर्तते. एवञ्च घृतस्तुतिपूर्वात् तस्मात् वाक्यात् अत्र घृताञ्जनत्वमेव कर्तव्यं, न तु तैलाञ्जनत्वम् इति बोधः. तैलाञ्जनत्वं वा कर्तव्यं, घृताञ्जनत्वं वा कर्तव्यम् इति संशये तेजो वै घृतम् इति तत्र घृतस्तुतिः दृश्यते इति. तादृशघृतस्तुतिरूपात् लिङ्गात्, लिङ्गस्य अर्थः पूर्वमेव उक्तः, तैलं व्यावर्तते. तैलस्य व्यावृत्य किं स्वीक्रियते? घृताञ्जनत्वं स्वीक्रियते इति. लिङ्गः शब्दस्य अन्यस्य सन्निधिः. शब्दस्य अन्यस्य सन्निधिः रामो जामदग्न्यः इत्युच्यते. रामशब्दे संशयः अस्ति इति पूर्वमेव उक्तं. जामदग्निः इत्युक्तौ तत्र संशयः नास्ति, जमदग्निपुत्रः. एवञ्च संशयरहितस्य
ജാമദഗ്നിശബ്ദസ്യ സമീപേ പ്രയോഗാത് രാമः പരശുരാമ ഏവ ഇതി ബോധः ജായത്തെ ഭാർഗവ ഏവ ഇതി ബോധः ജായത്തെ. രാമോ ജാമദഗ്ന്യः ജമദഗ്നിപുത്രः ജമദഗ്നിപുത്രः इति अत्र जामदग्निशब्दे उक्ते किं नास्ति, तत्र संशयः एव नास्ति. अतः रामशब्दस्य यद्यपि संशयः वर्तते तथापि जामदग्निरूपशब्दस्य सहयोगात् समीपे वर्तमानत्वात् रामः जमदग्निपुत्रः एवेति निश्चीयते. सामर्थ्यस्य उदाहरणमुच्यते अभिरूपाय कन्या देया इति. अभिरूपाय कन्या देया. अभिरूपाय सुन्दराय योग्याय योग्यरूपाय कन्या देया. तत्र सुन्दराय एव कन्या दीयते, न तु विरूपाय. कोऽपि आत्मनः पुत्रीं विरूपाय ददाति. अतः सुन्दराय एव ददाति इत्यतः अत्र सुन्दराय इति प्रयोगस्य न आवश्यकता. अत्र तत्पदं व्यर्थं सत् किं भवति, अभिरूपतराय इत्यर्थस्य बोधकं भवति. अभिरूपाय इत्युच्यते, अभिरूपाय एव कन्यां ददाति. अतः तत्र अभिरूपग्रहणं नावश्यकम्. अभिरूपग्रहणं व्यर्थं भवति. व्यर्थं सत् अभिरूपग्रहणं सामर्थ्याय कल्पते. कीदृश सामर्थ्यं भवति, अभिरूपतराय सुन्दरतराय देया इत्यर्थबोधः जायते. सामर्थ्यम् औचित्यमेव. औचित्यस्य उदाहरणमुच्यते यश्च निम्बं परशुना यश्चैनं मधुसर्पिष यश्चैनं गन्धमल्यद्यैः सर्वस्य कटुरेव सः इति. यश्च निम्बं परशुना यश्चैनं मधुसर्पिष यश्चैनं गन्धमल्यद्यैः सर्वस्य कटुरेव सः इति.